राजोवाच समः प्रियः सुहृद्ब्रह्मन् भूतानां भगवान् स्वयम् इन्द्रस्यार्थे कथं दैत्यानवधीद्विषमो यथा न ह्यस्यार्थः सुरगणैः साक्षान्निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणस्य हि इति नः सुमहाभागनारायणगुणान् प्रति संशयः सुमहान् जातस्तद्भवान् छेत्तुमर्हति। श्रीशुक उवाच साधु पृष्टं महाराज हरेश्चरितमद्भुतम् तत्र भागवतमाहात्म्यं भगवद्भक्तिवर्धनम् गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथाम् निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृतेः परः स्वमायागुणमाविश्य बाध्यबाधकताङ्गतः सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः न तेषां युगपद्राजन् ह्रास उन्नाह एव च जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान् तमसो यक्षरक्षांसि तत्कालानुगुणो भजन् ज्योतिरादिरिवा भाति सङ्घातान्न विविच्यते विन्दन्त्यात्मानमात्मस्थं मथित्वा कवयोऽन्ततः यदा शिसृक्षुः पुर आत्मनः परो रजसृजत्येष पृथक् स्वमायया सत्त्वं विचित्रासुरिरं सुरीश्वरः शयिष्यमाणस्तम ईरयत्यसौ कालञ्चरन्तं सृजतेष आश्रयः प्रधानपुंभ्यान्नरदेव सत्यकृत् स तत्र तत्रोभयसिद्धिमाप्नुयात् लिङ्गात्मनो लिङ्गगुणाश्च सन्ति य एष राजन्नपि काल ईशिता सत्त्वं सुरानीकमिवैधयत्यजः तत्प्रत्यनीकानसुरान् सुरप्रियो रजस्तमस्कान् प्रमिणोत्युरुश्रवाः स वै पुनः स्वसृष्टस्य स्थितिरक्षानुवृत्तये सत्त्वं सुरगणान् विष्णुरुपबृंहयते मुहुः अत्रैवोदाहृतः पूर्वमितिहासः सुरर्षिणा प्रीत्या महाक्रतौ राजन् पृच्छते जातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ वासुदेवे भगवति सायुज्यञ्चेदि भूभुजः तत्रासीनं सुरर्षिं राजा पाण्डुसुतः क्रतौ पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदम् युधिष्ठिर उवाच अहो ह्यत्यद्भुतं ह्येतद्दुर्लभैकान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैद्यस्य विद्विषः एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दयावेनो द्विजैस्तमसि पातितः दमघोषसुतः पाप आरभ्य कलभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्रश्च दुर्मतिः शपतो रसकृद्विष्णुं यद्ब्रह्म परमव्ययम् श्वित्रो न जातो जिह्वायान्नान्धं विविशतुस्तमः कथं तस्मिन् भगवति दुरवग्राह्यधामनि पश्यतां सर्वलोकानां लयमीयतुरञ्जसा एतद्भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना ब्रूह्येतदद्भुततमं भगवन्नत्र कारणम्। श्रीशुक उवाच राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुष्टः प्राहतमाभाष्य शृण्वन्त्याः सदसः कथाः। नारद उवाच निन्दनस्तव सत्कारन्यक्कारार्थं कलेवरम् प्रधानपरयो राजन् अविवेकेन कल्पितम् हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा वैषम्यमिह भूतानां ममाहमिति पार्थिव यन्निबन्धोऽभिमानो यन्तद्वधात् प्राणिनां वधः तथा न यस्य कैवल्यादभिमानोऽखिलात्मनः परस्येदमकर्तुर्हि हिंसा केनास्य कल्प्यते
तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्ज्यात् कथञ्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयतामियात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः पेशस्कृतारुद्धः कुड्येयान्तमनुस्मरन् संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवति मायामनुज ईश्वरे वैरेण धूतपाप्मानस्तमापुरनुचिन्तया कामात् स्नेहाद् भयाद्वेषाद्यथा भक्त्येश्वरे मनः आवेश्य तदघं हित्वा बहवस्तद्गतिं गताः गोप्यः कामाद्भयात् कंसोद्वेषाच्चैद्यादयो नृपाः सम्बन्धाद्वृष्णयस्नेहाद्यूयं भक्त्या वयं विभो कतमोऽपि न वेनस्य पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मातृश्वश्रेयो वश्चैद्योदन्तवक्रश्च पार्थिव पार्षदप्रवरौ विष्णोर्विप्रशापात्पदच्युतौ युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासाभिमर्शनः अश्रद्धेय इवा भाति हरेरेकान्तिनां भवः देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बन्धमेतदाख्यातुमर्हसि नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णोर्लोकं व्यदृच्छया सनन्दनादयो जग्मुश्चरन्तो भुवनत्रयम् पञ्चषड्ढायनार्भाभाः पूर्वेषामपि पूर्वजाः दिग्वाससः शिशून्मत्वा द्वास्थौ तान् प्रत्यषेधताम् अशपन् कुपिता एवं युवां वासन्न चार्हतः रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्ठामासुरीं योनिं बालिशौ यातमाश्वतः एवं शप्तौ स्वभवनात् पतन्तौ तैः कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वान् त्रिभिर्लोकाय कल्पताम् जज्ञाते तौ दितेः पुत्रौ दैत्यदानववन्दितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षोऽनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोद्धरोद्धारे बिभ्रतासौ करं वपुः हिरण्यकशिपुः पुत्रं प्रह्लादं भगवत्प्रियम् जिघांसुरकरोन्नानायातना मृत्युहेतवे तं सर्वभूतात्मभूतं प्रशान्तं समदर्शनम् भगवत्तेजसा स्पृष्टन्नाशक्नोद्धन्तुमुद्यमैः ततस्तौ राक्षसौ जातौ केशिन्यां विश्रवस्सुतौ रावणः कुम्भकर्णश्च सर्वलोकप्रतापिनौ तत्रापि राघवो भूत्वान्यहनच्छापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावद्य क्षत्रियौ जातौ मातृश्वस्रात्मजौ तव अधुना शापनिर्मुक्तौ कृष्णचक्रहतां हसौ वैरानुबन्धतीव्रेण ध्यानेनाच्युतसाम्यताम् नीतौ पुनर्हरेः पार्श्वं जग्मतुर्विष्णुपार्षदौ युधिष्ठिर उवाच विद्वेषोदयिते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन् येन प्रह्लादेऽप्यच्युतात्मनि नारद उवाच भ्रातर्येवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपो राजन् पर्यतप्यदृशाशुचा आह चेदं मृषा पूर्णः सन्दष्टदशनच्छदः कोपोज्ज्वलाभ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरम् करालदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत् हिरण्यकशिपुरुवाच
भो भो दानवदैते यद्विमूर्धं स्त्र्यक्षशम्बर शतबाहो हयग्रीव नमुचे पाक इल्वल विप्रचित्ते मम वचः पुलोमन् शकुनादयः शृणुतानन्तरं सर्वैः क्रियतामाशुमाचिरम् सपत्नैर्घातितः क्षुद्रैर्भ्राता मे दयितः सुहृत् पार्ष्णिग्राहेण हरिणा समेनाप्युपधावनैः तस्य त्यक्तस्वभावस्य घृणेर्मायावनौकसः भजन्तं भजमानस्य बालस्येवास्थिरात्मनः मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै युद्धप्रियं तर्पयिष्ये भ्रातरं मे हतव्यथः तस्मिन् कूटे हिते नष्टे कृन्तमूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणादिवौकसः तावद्यातभुवं यूयं ब्रह्मक्षत्रसमेधिताम् सूदयध्वन्तपो यज्ञस्वाध्यायव्रतदानकान् विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षिपितृभूतानां धर्मस्य च परायणम् यत्र यत्र द्विजागावो वेदावर्णाश्रमाः क्रियाः तन्तं जनपदं यातसन्दीपयत वृश्च्यत इति ते भर्तृनिर्देशमादाय शिरसा द्रुताः तथा प्रजानां कदनं विदधुः कदनप्रियाः पुरग्रामं व्रजोद्यानक्षेत्रारामाश्रमाकरान् खेटखर्वटघोषांश्च ददहुः पत्तनानि च केचित् खनित्रैर्बिभिदुस्सेतु प्राकारगोपुरान् आजीव्यांश्चिच्छिदुर्वृक्षान् केचित् परशुपाणयः प्रादहञ्छरणानन्ये प्रजानां ज्वलितोल्मुखैः एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः दिवं देवाः परित्यज्य भुवि चेरुरलक्षिताः हिरण्यकशिपुर्भ्रातुः सम्परेतस्य दुःखितः कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनिं शम्बरं धृष्टं भूतसन्तापनं वृकम् कालनेमिं महानाभं हरिश्मश्रुमथोत्कलम् तन्मातरं वृषद्भानुन्दितिं च जननीङ्गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बाम्बहे वधूः पुत्रा वीरं मार्हथ शोचितुम् रिपोरभिमुखे श्लाघ्यः शूराणां वध ईप्सितः भूतानामिह संवासः प्रपायामिव सुव्रते दैवेनैकत्र नीतानामुन्नीतानां तथा ध्रुवः नित्य आत्मा व्ययः शुद्धः सर्ववित् सर्वगः परः धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यथाम्भसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमतीव भू एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे ह्यलिङ्गो लिङ्गवानिव एष आत्मविपर्यासो ह्यलिङ्गे लिङ्गभावना एवं प्रिया प्रियैर्योगो वियोगः कर्म संसृतिः सम्भवश्च विनाशश्च शोकश्च विविधः स्मृतः अविवेकश्च चिन्ता च विवेकस्मृतिरेव च अत्राप्युदाहरन्तीममितिहासं पुरातनम् यमस्य प्रेतबन्धूनां संवादं तन्निबोधत उशीनरेष्वभूद्राजासु यज्ञ इति विश्रुतः सपत्नैर्निहतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं विभ्रष्टाभरणस्रजम् शरनिर्भिन्नहृदयं शयानमसृगाविलम् विकीर्णकेशं स्तब्धाक्षं संरम्भाद्दष्टदच्छदम् रजः कुण्ठमुखाम्भोजं छिन्नायुधभुजं मृधे उशीनरेन्द्रं विधिना तथा कृतं पतिं महिष्यः प्रसमीक्ष्य दुःखिताः
हतास्मनाथेति करैरुरोभृशङ्घन्त्यो मुहुस्तत्पदयोरुपापतन् रुदन्त्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्जन्त्यस्तैः कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणाः शुचन्द्रणां सृजन्त्य आक्रन्दनया विलेपिरे अहो विधात्रा करुणेन नः प्रभो भवान् प्रणीतोऽधिगगोचरन्दृशाम् उशीनराणामपि वृत्तितः पुरा कृतोऽधुना येन शुचां विवर्धनः त्वया कृतज्ञेन वयं महीपते कथं विना स्याम सुहृत्तमेन तत्रानुयानन्तव वीरपादयोः शुश्रूषतीनां दिश यत्र यास्यसि एवं विलपतीनां वै परिगृह्यमृतं पतिम् अनिच्छतीनां निरहारमर्कोस्तं सन्न्यवर्तत तत्र ह प्रेतबन्धूनामाश्रुत्य परिदेवनम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यम उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्रोद्भवस्तत्र गतं मनुष्यं स्वयं सधर्मा अनुशोचन्त्यपार्थम् अहो वयं धन्यतमा यदत्र त्यक्ताः पितृभ्यान्न विचिन्तयामः अभक्ष्यमाणा अबलावृकादिभिः स रक्षिता रक्षति यो हि गर्भे य इच्छयेष सृजतीदमव्ययो य एव रक्षत्यवलुम्पते यः तस्याबलाः क्रीडनमाहुरीशितुश्चराचरन्निग्रहसङ्ग्रहे प्रभोः पथिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहतं विनश्यति जीवत्यनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति भूतानि तैस्तैर्निजयोनिकर्मभिर्भवन्ति काले न भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथग् भौतिकमीयते गृहम् तथोदकैः पार्थिवतैजसैर्जनः कालेन जातो विकृतो विनश्यति यथा नलो दारुषु भिन्न ईयते यथा निलो देहगतः पृथक् स्थितः यथा नभः सर्वगतन्न सज्जते तथा गुणैः सर्वगुणाश्रयः परः सुयज्ञोऽनन्वयं शेते मूढाय मनुषोऽचथ यः श्रोतायोऽनुवक्तेह न स दृश्येत कर्हिचित् न श्रोता नानुवक्तायं मुख्योऽप्यत्र महानसुः यस्त्विहेन्द्रियवानात्मा स चान्यः प्राणदेहयोः भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभुः भजत्युत्सृजति ह्यन्यस्तच्चापि स्वेन तेजसा यावल्लिङ्गान्वितो ह्यात्मा तावत् कर्मनिबन्धनः ततो विपर्ययः क्लेशो मायायोगोऽनुवर्तते वितथाभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथः स्वप्नः सर्वमैन्द्रियकं मृषा अथ नित्यमनित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावः शोचतामिति लुब्धको विपिने कश्चित् पक्षिणान्निर्मितोऽन्तकः वितत्यजालं विदधे तत्र तत्र प्रलोभनम् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयोः कुलिङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जतसि चातन्त्या महिषी कालयन्त्रिता कुलिङ्गस्तान् तथापन्नान् निरीक्ष्य भृशदुःखितः स्नेहादकल्पः कृपणां पर्यदेव यदातुरः अहो अकरुणो देवस्त्रिया कृपणया विभुः कृपणं मानुषोचन्त्या दीनया किं करिष्यति कामन्नयतु मां देवः किमर्थेनात्मनो हि मे दीनेन जीवता दुःखं मन्देन विधुरायुषा कथं त्वजातपक्षांस्तान् मातृहीनान् बिभर्म्यहम् मन्दभाग्या प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विरुवन्तमारात् प्रिया वियोगातुरमश्रुकण्ठम्
तदैव तं शाकुनिकश्चरेण विव्याधकालप्रहितो निलीनः। एवं यूयमपश्यन्त्य आत्मापायमबुद्धयः नैनं प्राप्स्यथ शोचन्त्यः पतिं वर्षशतैरपि। हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मे निरे सर्वमनित्यमयथोत्थितम् यम एतदुपाख्याय तत्रैवान्तरधीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकम् ततः शोचतमायूयं परञ्चात्मानमेव च क आत्मा कः परो वात्र स्वीयः पारक्य एव च स्वपराभिनिवेशेन विना ज्ञानेन देहिनः। नारद उवाच इति दैत्यपतेर्वाक्यं दितिराकर्ण्यसस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत्। नारद उवाच हिरण्यकशिपू राजन्न जेयमजरामरम् आत्मानमप्रतिद्वन्द्वमेकराजं व्यधित्सत स तेऽपे मन्दरद्रोण्यान् तपः परमदारुणम् ऊर्ध्वबाहुर्नभो दृष्टिः पादाङ्गुष्ठाश्रितावनिः जटादीधितिभीरेजे संवर्तार्क इवांशुभिः तस्मिंसपस्तप्यमाने देवास्थानानि भेजिरे तस्य मूर्ध्नः समुद्भूतः स धूम्रोऽग्निस्तपोमयः तिर्यगूर्ध्वमधो लोकानतपद्विश्वगीरितः चुक्षुभुर्नद्युदन्वन्तः सद्वीपाद्रिश्च चालभूः निपेतुः सग्रहास्तारा जज्वलुश्च दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुः सुराः धात्रे विज्ञापयामासुर्देवदेव जगत्पते दैत्येन्द्रतपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमं ब्रह्मन् विधेहि यदि मन्यसे लोकान् यावन्नङ्क्षयन्ति बलिहारास्तव प्रभो तस्यायं किल सङ्कल्पश्चरतो दुश्चरन्तपः श्रूयतां किन्न विदितं तवापि विनिवेद्यते सृष्ट्वा चराचरमिदं तपो योगसमाधिना अध्यास्ते सर्वधिष्ण्येभ्यः परमेष्ठी निजासनम् तदहं वर्धमानेन तपो यज्ञसमाधिना कालात्मनोश्च नित्यत्वात् साधयिष्ये तथात्मनः अन्यथेदं विधास्येऽहमयथा पूर्वमोजसा किमन्यैः कालनिर्धूतैः कल्पान्तैर्वैष्णवादिभिः इति शुश्रुमनिर्बन्धं तपः परममास्थितः विधत्स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वर तवासनं हि जगतां पारमेष्ठ्यं जगत्पते भवाय श्रेयसे भूत्यै क्षेमाय विजयाय च इति विज्ञापितो देवैर्भगवानात्मभूर्नृप परीतो भृगुदक्षाद्यैर्ययौ दैत्येश्वराश्रमम् तन्ददर्श प्रतिच्छन्नं वल्मीकतृणकीचकैः पिपीलिकाभिराकीर्णं मेदस्त्वं मांसशोणितम् तपन्तं तपसा लोकान् यथा भाविततं रविम् विलक्ष्य विस्मितः प्राह हसंस्तं हंसवाहनः ब्रह्मोवाच उत्तिष्ठोत्तिष्ठ भद्रन्ते तपःसिद्धोऽसि काश्यप वरदोऽहमनुप्राप्तो व्रियतामीप्सितो वरः अद्राक्षमहमेतत्ते हृत्सारं महदद्भुतम् दंशभक्षितदेहस्य प्राणाः ह्यस्थिषु शेरते नैतत्पूर्वर्षयश्चक्रुर्न करिष्यन्ति चापरे निरम्बुर्धारयेत् प्राणान् को वै दिव्यसमाश्यतम् व्यवसायेन तेनेन दुष्करेण मनस्विभिः तपोनिष्ठेन भवता जितोऽहन्दिति नन्दन ततस्त आशिषः सर्वा ददाम्यसुरपुङ्गव मर्त्यस्य ते ह्यमर्त्यस्य दर्शनं न च निष्फलम्
नारद उवाच इत्युक्त्वा दिभवो देवो भक्षिताङ्गं पिपीलिकैः कमण्डलुजलेनौक्षद्दिव्येनामोघराधसा स तत्कीचकवल्मीकात् सह वोजो बलान्वितः सर्वावयवसम्पन्नो वज्रसंहननो युवा उत्थितस्तप्तहेमाभो विभावसुरिवैधसः स निरीक्ष्याम्बरे देवं हंसवाहनमास्थितम् ननाम शिरसा भूमौ तद्दर्शनमहोत्सवः उत्थाय प्राञ्जलिः प्रह्व ईक्षमाणो दृशा विभुम् हर्षाश्रुपुलकोद्भेदो गिरा गद्गदया गृणत् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योऽन्धेन तमसावृतम् अभिव्यनग्जगदिदं स्वयं ज्योतिस्वरोचिषा आत्मना त्रिवृता चेदं सृजत्यवतिलुम्पति रजःसत्त्वतमो धाम्ने पराय महते नमः नमाद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनो बुद्धिविकारैर्व्यक्तिमीयुषे त्वमीशिषे जगतस्तस्थुषश्च प्राणेन मुख्येन पतिः प्रजानां चित्तस्य चित्तिर्मनेन्द्रियाणां पतिर्महाभूतगुणाशयेशः त्वं सप्ततन्तून् वितनोषि तन्वात्रय्या चतुर्होत्रकविद्यया च त्वमेकात्मात्मवतामनादिरनन्तपारः कविरव्ययात्मा त्वमेव कालो निमिषो जनानामायुर्लवाद्यावयवैः क्षिणोषि कूटस्थात्मा परमेष्ठ्यजो महान् त्वं जीवलोकस्य च जीवात्मा त्वत्तः परन्नापरमप्यनेजदेजच्च किञ्चिद् व्यतिरिक्तमस्ति विद्याकलास्ते तनवश्च सर्वा हिरण्यगर्भोऽसि बृहत्त्रिपृष्ठः व्यक्तं विभो स्थूलमिदं शरीरं येनेन्द्रियप्राणमनोगुणांस्त्वं भुङ्क्ते स्थितो धामनि पारमेष्ठ्ये अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदमखिलं ततं चिदचिच्छक्तियुक्ताय तस्मै भगवते नमः यदि दास्यस्यभिमतान् वरान् मे वरदोत्तमा भूतेभ्यस्त्वद्विसृष्टेभ्यो मृत्युर्मा भून्मम प्रभो नान्तर्बहिर्दिवा नक्तमन्यस्मादपि चायुधैः न भूमौ नाम्बरे मृत्युर्न नरैर्न मृगैरपि व्यसुभिर्वा सुमद्भिर्वा सुरासुरमहोरगैः अप्रतिद्वन्द्वता युद्धे ऐकपत्यञ्च देहिनाम् सर्वेषां लोकपालानां महिमानं तथात्मनः तपोयोगप्रभावेन यो नरिष्यति कर्हिचित् नारद उवाच एवं वृतः शतधृतिः हिरण्यकशिपो रथ प्रादात्तत्तपसा प्रीतो वरान् तस्य सुदुर्लभान् ब्रह्मोवाच ताते मे दुर्लभाः पुंसो यान् वृणीषे वरान् मम तथापि वितराम्यङ्गवरान् यदपि दुर्लभान् ततो जगाम भगवानमोघानुग्रहो विभुः पूजितो सुरवर्येण स्तूयमानः प्रजेश्वरैः एवं लब्धवरो दैत्यो बिभ्रद्धेममयं वपुः भगवत्यकरोद्वेषं भ्रातुर्वधमनुस्मरन् स विजित्य दिशः सर्वा लोकांश्च त्रीन्महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरगान् सिद्धचारणविद्याध्रान् ऋषीन् पितृपतीन् मनून् यक्षरक्षः पिशाचेशान् प्रेतभूतपतीनपि सर्वसत्त्वपतीन् जित्वा वशमानीय विश्वजित् जहारलोकपालानां स्थानानि सह तेजसा देवोद्यानश्रिया जुष्टमध्यास्ते स्म त्रिविष्टपम् महेन्द्रभवनं साक्षान्निर्मितं विश्वकर्मणा त्रैलोक्यलक्ष्म्यायतनमध्युवासाखिलर्धिमत् यत्र विद्रुमसोपाना महामरकता भुवः यत्र स्फटिककुड्यानि वैदूर्यस्तम्भपङ्क्तयः
यत्र चित्रवितानानि पद्मरागासनानि च पयःफेननिभाशय्या मुक्ता दामपरिच्छदाः कूजद्भिर्नूपुरैर्देव्यः शब्दयन्त्य इतस्ततः रत्नस्थलेषु पश्यन्ति सुदतीः सुन्दरं मुखम्। तस्मिन्महेन्द्रभवने महासुरो महाबलो निर्जितलोक एकराट् रेमेऽभिवन्द्याङ्घ्रियुगः सुरादिभिः प्रतापितैरूर्जितचण्डशासनः तमङ्गमत्तं मधुनोरुगन्धिना विवृत्तताम्राक्षमशेषधिष्ण्यपाः उपासतोपायनपाणिभिर्विना त्रिभिस्तपो योगबलौजसां पदम् जगुर्महेन्द्रासनमोजसा स्थितं विश्वावसुस्तुम्बुरुरस्मदादयः गन्धर्वसिद्धा ऋषयोस्तुवन्मुहुर्विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमिभिः क्रतुभिर्भूरि दक्षिणैः इज्यमानो हविर्भागानग्रहीत् स्वेन तेजसा अकृष्टपत्या तस्यासीत् सप्तद्वीपवती मही तथा कामदुघाद्यौश्च नानाश्चर्यपदन्नभः रत्नाकराश्च रत्नानि तत्पत्न्यश्चोहुरूर्मिभिः क्षारसीधुघृतक्षौद्रदधिक्षीरामृतोदकाः शैलाद्रोणीभिराक्रीडं सर्वर्तुषु गुणान्द्रुमाः दधारलोकपालानामेक एव पृथग्गुणान् स इत्थन्निर्जितककुबेकराड्विषयान् प्रियान् यथोपजोषं भुञ्जानो नातृप्यदजितेन्द्रियः एवमैश्वर्यमत्तस्य दृप्तस्योच्छास्त्रवर्तिनः कालो महान् व्यतीयाय ब्रह्मशापमुपेयुषः तस्योग्रदण्डसंविघ्नाः सर्वे लोकाः सपालकाः अन्यत्रालब्धशरणाः शरणं ययुरच्युतम् तस्यै नमोऽस्तु काष्ठायै यत्रात्मा हरिरीश्वरः यद्गत्वा न निवर्तन्ते शान्ताः सन्न्यासिनो मलाः इति ते संयतात्मानः समाहितधियो मलाः उपतस्थुर्हृषीकेशं विनिद्रावायुभोजनाः ॐ नमो भगवते महापुरुषाय महात्मने विशुद्धानुभवानन्दसन्दोहाय यतो भयम् तेषामाविरभूद्वाणी अरूपा मेघनिस्वना सन्नादयन्ती ककुभः साधूनामभयङ्करी मा भैष्टविबुधः श्रेष्ठाः सर्वेषां भद्रमस्तु वः मद्दर्शनं हि भूतानां सर्वश्रेयोपपत्तये ज्ञातमेतस्य दौरात्म्यं दैतेयापसदस्य यत् तस्य शान्तिं करिष्यामि कालस्तावत् प्रतीक्ष्यताम् यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः स वा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुताय महात्मने प्रह्लादाय यदा द्रुह्येद्धनिष्येऽपि वरोर्जितम् नारद उवाच इत्युक्ता लोकगुरुणा तं प्रणम्य दिवौकसः न्यवर्तन्त गतोद्वेगा मेनिरे चासुरं हतम् तस्य दैत्यपतेः पुत्राश्चत्वारः परमाद्भुताः प्रह्लादो भून्महान् तेषां गुणैर्महदुपासकः ब्रह्मण्यः शीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत् सर्वभूतानामेकः प्रियसुहृत्तमः दासवत्सन्नतार्याङ्घ्रिः पितृवद्दीनवत्सलः भ्रातृवत्सदृशे स्निग्धो गुरुष्वीश्वरभावनः विद्यार्थरूपजन्माद्यैर्मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेष्ववस्तुदृक् दान्तेन्द्रियप्राणशरीरधीः सदा प्रशान्तकामो रहितासुरोऽसुरः यस्मिन्महागुणा राजन् गृह्यन्ते कविभिर्मुहुः न तेऽधुनाभिधीयन्ते यथा भगवतीश्वरे यं साधुगाथा सदसि रिपवोऽपि सुरा नृप
प्रतिमानं प्रकुर्वन्ति किमुतान्ये भवादृशाः गुणैरलमसङ्ख्येयैर्माहात्म्यं तस्य सूच्यते वासुदेवे भगवति यस्य नैसर्गिकी रतिः न्यस्तक्रीडनको बालो जडवत्तन्मनः सदा कृष्णग्रहगृहीतात्मा न वेद जगदीदृशम् आसीनः पर्यटन्नश्नन् शयानः प्रपिबन् ब्रुवन् नानुसन्दध एतानि गोविन्दपरिरक्षितः क्वचिद्रुदति गोविन्दचिन्ताचञ्चलचेतनः क्वचिद्धसति तच्चिन्ताह्लाद उद्गायति क्वचित् नदति क्वचिदुत्कण्ठो विलज्जो नृत्यति क्वचित्तद्भावनायुक्तस्तन्मयोऽनुचकारः क्वचिदुत्पुलकस्तूष्णीमशेषस्पर्शनिःस्पृहः अस्पन्दप्राण आनन्दसलिलामीलिते क्षणः स उत्तमश्लोकपदारविन्दयोर्निषेवया किञ्चन सङ्गलब्धया तन्वन्परान्निर्वृतिमात्मनो मुहुर्दुःसङ्गहीनः स्वमनःशमं व्यधात् तस्मिन्महाभागवते महाभागे महात्मनि हिरण्यकशिपूराजन् अकरोदघमात्मजे युधिष्ठिर उवाच देवर्ष एतदिच्छामो वेदितुं तव सुव्रत यदात्मजाय शुद्धाय पिता धात्साधवे अघम् पुत्रान् विप्रतिकूलाश्च पितरः पुत्रवत्सलाः उपालभन्ते शिक्षार्थं नैवाघमपरे यथा किमुतानुवशान् साधून् तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन्नस्माकं विधम प्रभो पितुः पुत्राय यद्वेषो मरणाय प्रयोजितः नारद उवाच पौरोहित्याय भगवान् वृतः काव्यः किलासुरैः षण्डामर्कौ सुतौ तस्य दैत्यराजगृहान्तिके तौ राज्ञा प्रापितं बालं प्रह्लादन्नयकोविदम् पाठयामास तुः पाठ्यानन्यांश्चासुरबालकान् यत्तत्र गुरुणा प्रोक्तं शुश्रुवे न पपाठः न साधु मनसा मेने स्वरूपा सद्ग्रहाश्रयम् एकदा सुरराट् पुत्रमङ्कमारोप्य पाण्डव पप्रच्छ कथ्यतां वत्स मन्यते साधु यद्भवान् प्रह्लाद उवाच तत्साधु मन्ये सुरवर्यदेहिनां सदा समुद्विग्नधियामसद्ग्रहात् हित्वात्मपातं गृहमन्धकूपं वनं गतो यद्धरिमाश्रयेत नारद उवाच श्रुत्वा पुत्रगिरो दैत्यः परपक्षसमीहिताः जहास बुद्धिर्बालानां भिद्यते परबुद्धिभिः सम्यग्विधार्यतां बालो गुरुगेहे द्विजातिभिः विष्णुपक्षप्रतिच्छन्नैर्न भिद्येतास्य धीर्यथा गृहमानीतमाहूय प्रह्लादं दैत्ययाजकाः प्रशस्य श्लक्ष्णया वाचा समपृच्छन्तसामभिः वत्स प्रह्लाद भद्रन्ते सत्यं कथय मामृषा बालानतिकुतस्तुभ्यमेष बुद्धिविपर्ययः बुद्धिभेदः परकृत उताहोते स्वतो भवेत् भण्यतां श्रोतुकामानां गुरूणां कुलनन्दन प्रह्लाद उवाच परस्वश्चेत्यसद्ग्राहः पुंसां यन्मायया कृतः विमोहितधियान् दृष्टः तस्मै भगवते नमः स यदानुगतः पुंसां पशुबुद्धिर्विभिद्यते अन्य एष तथान्योऽहमिति देहगता सती स एष आत्मा स्वपरेत्य बुद्धिभिर्दुरन्वयानुक्रमणो निरुच्यते मुह्यन्ति यद्वर्त्मनि वेदवादिनो ब्रह्मादयो ह्येष भिनत्ति मे मतिम् यथा भ्राम्यत्ययो ब्रह्मन् स्वयमाकर्षसन्निधौ तथा मे भिद्यते चेतश्चक्रपाणौ यदृच्छया नारद उवाच एतावद्ब्राह्मणा योक्त्वा विरराम महामतिः
तन्निर्भर्त्स्याथ कुपितः सुदीनो राजसेवकः आनीयतामरे वेत्रमस्माकमयशस्कृतः कुलाङ्गारस्य दुर्बुद्धेश्चतुर्थोऽस्योदितो दमः दैतेयचन्दनवने जातोऽयं कण्टकद्रुमः तन्मूलोन्मूलपरशोर्विष्णोर्नालायितोर्भकः इति तं विविधोपायैर्भेषयन्तर्जनादिभिः प्रह्लादं ग्राहयामास त्रिवर्गस्योपपादनम् ततयेनं गुरुर्ज्ञात्वा ज्ञातज्ञेयचतुष्टयम् दैत्येन्द्रं दर्शयामास मातृमृष्टमलङ्कृतम् पादयोः पतितं बालं प्रतिनन्द्याशिषासुरः परिष्वज्य चिरन्दोर्भ्यां परमामापनिर्वृतिम् आरोप्याङ्कमवघ्राय मूर्धन्यः शुकलाम्बुभिः आसिञ्चन् विकसद्वक्त्रमिदमाह युधिष्ठिर प्रह्लादानूद्यतान्तातस्वधीतं किञ्चिदुत्तमम् कालेनैतावतायुष्मन् यदशिक्षद्गुरोर्भवान् प्रह्लाद उवाच श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम् इति पुंसार्पिता विष्णौ भक्तिश्चेन्नवलक्षणा क्रियते भगवत्यद्धा तन्मन्ये धीतमुत्तमम् नारद उवाच निशम्यैतत्सुतवचो हिरण्यकशिपुस्तदा गुरुपुत्रमुवाचेदं मृषा प्रस्फुरिताधरः हिरण्यकशिपुरुवाच ब्रह्मबन्धो किमेतत्ते विपक्षं श्रयता सता असारं ग्राहितो बालो मामनादृत्य दुर्मते सन्ति ह्यसाधवो लोके दुर्मैत्राश्छद्मवेषिणः तेषामुदेत्यघङ्काले रोगः पातकिनामिव गुरुपुत्र उवाच न मत्प्रणीतं न परप्रणीतं सुतो वदत्येष तवेन्द्रशत्रो नैसर्गिकीयं मतिरस्य राजन्नियच्छ मन्युं क्व तदात्ममानः नारद उवाच गुरुणैवं प्रतिप्रोक्तो भूय आहासुरः सुतं न चेद्गुरुमुखीयन्ते कुतो भद्रा सती मतिः प्रह्लाद उवाच मतिर्न कृष्णे परतः स्वतो वा मिथोऽभिपद्येत गृहव्रतानाम् अदान्तगोभिर्विशतान्तमिस्रं पुनः पुनश्चरवितचर्वणानाम् न ते विदुस्वार्थगतिं हि विष्णुं दुराशया ये बहिरर्थभावाः अन्धा यथान्धैरुपनीयमाना वाचीशतन्त्या मुरुदां निबद्धाः नैषां मतिस्तावदुरुक्रमाघ्रिं स्पृशत्यनर्थापगमो यदुत्थः महीयसां पादरजोऽभिषेकं निष्किञ्चनानान्न वृणीत यावत् नारद उवाच इत्युक्त्वोपरतं पुत्रं हिरण्यकशिपूरुषा अन्धीकृतात्मा स्वोत्सङ्गान्निरस्यत महीतले आहामरशरुषाविष्टः कषायीकृतलोचनः हिरण्यकशिपुरुवाच वध्यतामाश्वयं वध्यो निस्सारयतनैरुताः अयं मे भ्रातृहाशोच्यो हित्वा स्वान् सुहृदोधमः पितृव्यहन्तुः पादौ यो विष्णोर्दासवदर्चति विष्णोर्वा साध्वसौ किन्नु करिष्यत्यसमञ्जसः सौहृदं दुस्त्यजं पित्रोरत्यजत्पञ्चहायनः परोऽप्यपत्यं हितकृद्यथौषधं स्वदेहजोऽप्यामयवत्सुतो हितः छिन्द्यात्तदङ्गं यदुतात्मनो हितं शेषं सुखं जीवति यद्विसर्जनात् सर्वैरुपायैर्हन्तव्यः सम्भोगशयनासनैः सुहृल्लिङ्गधरः शत्रुर्मुनेर्दुष्टमिवेन्द्रियम् नैऋतास्ते समुद्दिष्टा भर्त्रा वैशूलपाणयः तिग्मदंष्ट्राः करालस्याः ताम्रश्मश्रुशिरोरुहाः नदन्तो भैरवन्नादं छिन्धिभिन्धीति वादिनः
आसीनं चाहनं शूलैः प्रह्लादं सर्वमर्मसु परे ब्रह्मण्यनिर्देश्ये भगवत्यखिलात्मनि युक्तात्मन्यफला आसन्नपुण्यस्येव तत्क्रियाः प्रयासेऽपि हते तस्मिन् दैत्येन्द्रः परिशङ्कितः चकार तद्वधोपायान् निर्बन्धेन युधिष्ठिर दिग्गजैर्दन्दशूकेन्द्रैरभिचारावपातनैः मायाभिः सन्निरोधैश्च गरदानैरभोजनैः हिमवायुवग्निसलिलैः पर्वताक्रमणैरपि न शशाक यदा हन्तुमपापमसुरः सुतम् चिन्तां दीर्घतमां प्राप्तस्तत्कर्तुं नाभ्यपद्यत एष मे बह्वसाधूक्तो वधोपायाश्च निर्मिताः तैस्तैर्द्रोहैरसद्धर्मैर्मुक्तः स्वेनैव तेजसा वर्तमानो विदूरे वै बालोऽप्यजडधीरयम् न विस्मरति मे नार्यं शुनश्येप इव प्रभुः अप्रमेयानुभावोऽयमकुतश्चिद्भयो मरः नूनमेतद्विरोधेन मृत्युर्मे भविता न वा इति तच्चिन्तया किञ्चिन्म्लानश्रियमधोमुखम् षण्डामर्कावौशनसौ विविक्त इति होचतुः जितं त्वयैकेन जगत्त्रयं भ्रुवोर्विजृम्भणत्रस्तसमस्तधिष्ण्यपम् न तस्य चिन्त्यं तव नाथ चक्ष्महे न वै शिशूनां गुणदोषयोः पदम् इमं तु पाशैर्वरुणस्य बद्ध्वा निधेहि भीतो न पलायते यथा बुद्धिश्च पुंसो वयसार्यसेवया यावद्गुरुर्भार्गव आगमिष्यति तथेति गुरुपुत्रोक्तमनुज्ञायेदमब्रवीत् धर्मा ह्यस्योपदेष्टव्या राज्ञां ये गृहमेधिनाम् धर्ममर्थं च कामं च नितराञ्चानुपूर्वशः प्रह्लादायोचतु राजन् प्रश्रितावनताय च यथा त्रिवर्गं गुरुभिरात्मने उपशिक्षितम् न साधु मेने तच्छिक्षां द्वन्द्वारामोपवर्णिताम् यदाचार्यः परावृत्तो गृहमेधीयकर्मसु वयस्यैर्बालकैस्तत्र सोपहूतः कृतक्षणैः अथ तान् श्लक्ष्णया वाचा प्रत्याहूय महाबुधः उवाच विद्वान् तन्निष्ठां कृपया प्रहसन्निव ते तु तद्गौरवात् सर्वे त्यक्तक्रीडापरिच्छदाः बाला न दूषितधियो द्वन्द्वारामेरिते हितैः पर्युपासत राजेन्द्रतन्यस्तहृदयेक्षणाः तानाह करुणो मैत्रो महाभागवतोऽसुरः प्रह्लाद उवाच हन्तार्भकामे शृणुत वचो वः सर्वतः शिवम् वयस्यान् पश्यतमृतान् क्रीडान् धामा प्रमाद्यथ नेतः पुरातना बाला आत्मनोऽर्थे प्रियैषिणः गुरूक्तमपि न ग्राह्यं यदनर्थेऽर्थकल्पनम् यदुक्त्या न प्रबुध्येत सुप्तस्त्वज्ञाननिद्रया न श्रद्दध्यान्मतन्तस्य यथान्धो ह्यन्धनायकः कः शत्रुः क उदासीनः किं मित्रं चेह आत्मनः भवत्स्वपि न यैः किं स्याद्दैवं सम्पद्विपत्पदम् यो न हिंस्याद्धर्मकाममात्मानं स्वजने वशः पुनः श्रीलोकयोर्हेतुः स मुक्तान्ध्योतिदुर्लभः प्रह्लाद उवाच कौमार आचरेत् प्राज्ञो धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तदप्यध्रुवमर्थदम् यदा हि पुरुषस्येह विष्णोः पादोपसर्पणम् यदेष सर्वभूतानां प्रिय आत्मेश्वरः सुहृत् सुखमैन्द्रियकन्दैत्यादेहयोगेन देहिनाम् सर्वत्र लभ्यते दैवाद्यथा दुःखमयत्नतः तत्प्रयासो न कर्तव्यो यत आयुर्व्ययः परम् न तथा विन्दते क्षेमं मुकुन्दचरणाम्बुजम्
ततो यतेत कुशलः क्षेमाय च यमाश्रितः शरीरं पौरुषं यावन्न विपद्येत पुष्कलम् पुंसां वर्षशतं ह्यायुः तदर्धं चाजितात्मनः निष्फलं यदसौ रात्र्यां शेतेऽन्धं प्रापितस्तमः मुग्धस्य बाल्यकौमारैः क्रीडतो याति 20 जरयाग्रस्तदेहस्य यात्यकल्पस्य 20 दुरापूरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्य प्रमत्तस्यापयातिः पश्यध्वं मतिवैषम्यज्ञातीनान्नः कुटुम्बिनाम् श्रेयो विघातादायासादीहतामनुसंसृतिम् को गृहेषु पुमान् सक्तमात्मानमजितेन्द्रियः स्नेहपाशैर्दृढं बद्धमुत्सहेत विमोचितुम् कोऽन्वर्थतृष्णां विसृजेत् प्राणेभ्योऽपि य ईप्सितः यङ्क्रीणात्यसुभिः प्रेष्ठैस्तस्करः सेवको वणिक् कथं प्रियाया अनुकम्पितायाः सङ्गं रहस्यं रुचिरांश्च मन्त्रान् सुहृत्सुतस्नेहवशः शिशूनां कलाक्षराणामनुरक्तचित्तः प्रत्तास्मरंस्तादुहितॄर्हृदय्या भ्रातॄन् स्वश्रूर्वा पितरौ च दीनौ गृहान् मनोज्ञान् रुचिरच्छदां च वृत्तिश्च कुल्याः पशुभृत्यवर्गान् त्यजेत कोशस्थ इवेहमानः कर्माणि लोभादवितृप्तकामः औपस्थ्यजैव्यं बहुमन्यमानः कथं विरज्येत दुरन्तमोहः कुटुम्बपोषाय च यन्निजायुर्न बुध्यतेऽर्थं विहितं प्रमत्तः सर्वत्र तापत्रयदुःखितात्मा निर्विद्यते न स्वकुटुम्बरामः वित्तेषु नित्याभिनिविष्टचेता विद्वांश्च दोषं परवित्तहर्तुः प्रेत्येह वाथाप्यजितेन्द्रियस्तदशान्तकामो हरते कुटुम्बी विद्वानपीत्थन्दनुजाः कुटुम्बं पुष्णन् स्वलोकाय न कल्पते वै यस्वीयपारक्यविभिन्नभावस्तमः प्रपद्येत यथा विमूढः यतो न कश्चित् क्व च कुत्र विद्वान् दीनं स्वमात्मानमलं समर्थः विमोचितुं वामदृशां विहारक्रीडा मृगो यन्निगडोक्षिसर्गः ततो विदूरात् परिहृत्य दैत्यादैत्येषु सङ्गं विषयात्मकेषु उपेतनारायणमादिदेवं समुक्तसङ्गैरिषितोपवर्गः न ह्यच्युतं प्रेणयतो बह्वायासोऽसुरात्मजाः आत्मत्वात् सर्वभूतानां सिद्धत्वादिह सर्वतः परावरेषु भूतेषु ब्रह्मान्तस्थावरादिषु भौतिकेषु विकारेषु भूतेष्वथ महत्सु च गुणेषु गुणसाम्ये च गुणव्यतिकरे तथा एक एव परो ह्यात्मा भगवानीश्वरो व्ययः प्रत्यगात्मस्वरूपेण कालरूपेण च स्वयं व्याप्यव्यापकनिर्देश्यो ह्यनिर्देश्यो विकल्पितः केवलानुभवानन्दस्वरूपः परमेश्वरः माययान्तर्हितैश्वर्य ईयते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् भावमासुरमुन्मुच्यतया तुष्यत्यधोक्षजः तुष्टे च तत्र किमलभ्यमनन्त ईशे किन्तैर्गुणव्यतिकरैरिह येनु सिद्धाः धर्मादिभिः किमगुणेन च काङ्क्षितेन सारञ्जुषाञ्चरणयोरुपगायतान्नः धर्मार्थकाम इति यो विहितस्त्रिवर्ग ईक्षात्रयी नयदमौ विविधा च वार्ता मन्येतदेतदखिलं निगमस्य सत्यं स्वात्मार्पणं ससुहृदः परमस्य पुंसः ज्ञानं तदेतदमलं दुरवापमाह नारायणो नरसखः किल नारदाय एकान्तिनां भगवतस्तदकिञ्चनानां पादारविन्दरजसा प्लुतदेहिनां स्यात् श्रुतमेतन्मया पूर्वं ज्ञानं विज्ञानसंयुतम् धर्मं भागवतं शुद्धं नारदाद्देवदर्शनात् दैत्यपुत्रावूचुः
प्रह्लादत्वं वयं चापि नर्तेऽन्यं विद्महे गुरुम् एताभ्यां गुरुपुत्राभ्यां बालानामपि हीश्वरः बालस्यान्तः पुरस्थस्य महत्सङ्गो दुरन्वयः छिन्धिनः संशयं सौम्य स्याच्चेद्विस्रम्भकारणम्। नारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमानस्तान् स्मरन् मदनुशासनम्। प्रह्लाद उवाच पितरिप्रस्थितेऽस्माकं तपसे मन्दराचलम् युद्धोद्योगं परञ्चक्रुर्विबुधा दानवान् प्रति पिपीलिकैरहिरिवदिष्ट्या लोकोपतापनः पापेन पापो भक्षीति वादिनो वासवादयः तेषामतिबलोद्योगं निशम्यासुरयूथपाः वध्यमानाः सुरैर्भीता दुद्रुवुः सर्वतो दिशम् कलत्रपुत्रवित्ताप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिताः सर्वे प्राणपरीप्सवः व्यलुम्पन् राजशिबिरममराजयकाशिनः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमानां भयोद्विग्नां रुदन्तीं कुररीमिव यदृच्छया गतस्तत्र देवर्षिर्ददृशे पथि प्राहमैनां सुरपते नेतुमर्हस्य नागसीं मुञ्च मुञ्च महाभागसतीं परपरिग्रहम्। इन्द्र उवाच आस्ते स्या जठरे वीर्यमविषह्यं सुरद्विषः आस्यतां यावत् प्रसवं मोक्ष्येऽर्थपदवीं गतः। नारद उवाच अयन्निष्किल्बिषः साक्षान्महाभागवतो महान् न त्वया प्राप्स्यते संस्थामनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रो देवर्षेर्मानयन् वचः अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययौ ततो नो मातरमृषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां भद्रे यावत्ते भर्तुरागमः तथेत्यवात्सीद्देवर्षेरन्ति साप्यकुतो भया यावद्दैत्यपतिर्घोरात्तपसो नन्यवर्तत ऋषिं पर्यचरत्तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायेच्छाप्रसूतये ऋषिः कारुणिकस्तस्याः प्रादादुभयमीश्वरः धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलम् तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान्मातुस्तिरो दधे ऋषिणानुगृहीतं मान्नाधुनाप्यजहात् स्मृतिः भवतामपि भूयान्मे यदि श्रद्दधते वचः वैशारदी धीश्रद्धातस्त्रीबालानां च मे यथा जन्माद्याः षडिमे भावा दृष्टा देहस्य नात्मनः फलानामिव वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्यो व्ययः शुद्ध एकः क्षेत्रज्ञ आश्रयः अविक्रियस्वदृग्हेतुर्व्यापको संज्ञनावृतः एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः अहं ममेत्यतद्भावं देहादौ मोहजं त्यजेत् हेमं यथा ग्रावसु हेमकारः क्षेत्रेषु योगैस्तदभिज्ञ आप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैरध्यात्मविद्ब्रह्मगतिं लभेत अष्टौ प्रकृतयः प्रोक्तास्त्रय एव हि तद्गुणाः विकाराः षोडशाचार्यैः पुमानेकः समन्वयात् देहस्तु सर्वसङ्घातो जगत्तस्थुरिति द्विधा अत्रैव मृग्यः पुरुषो नेति नेतीत्यतत्यजन् अन्वयव्यतिरेकेण विवेकेनागतात्मना सर्गस्थानसमाम्नायैर्विमृशद्भिरसत्वरैः बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः
एभिस्त्रिवर्णैः पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः सरूपमात्मनो धत्ते गन्धैर्वायुरिवान्वयात् एतद्वारो हि संसारो गुणकर्मनिबन्धनः अज्ञानमूलो पार्थोऽपि पुंसस्वप्नैवाप्यते मनोमयत्वात् सर्वार्थाः स्वप्नजागरयोः समाः दृष्टानर्थानपि ध्यातुः शोकमोहभयप्रदाः तस्माद्भवद्भिः कर्तव्यः कर्मणान् त्रिगुणात्मनाम् बीजनिर्हरणे योगः प्रवाहो परमो धियः तत्रोपायसहस्राणामयं भगवतोदितः यदीश्वरे भगवति भक्तिः स्यान्नान्यथा रतिः गुरुशुश्रूषया भक्त्या सर्वलाभार्पणेन च संगेन साधुभक्तानामीश्वराराधनेन च श्रद्धया तत्कथायाञ्च कीर्तनैर्गुणकर्मणाम् तत्पादाम्बुरुहध्यानात् तल्लिङ्गेक्षार्हणादिभिः हरिः सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधुमानयेत् एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवति यया संलभते रतिम् निशम्य कर्माणि गुणानतुल्यान् वीर्याणि लीलातनुभिः कृतानि यदातिहर्षोत्पुलकाश्रुगद्गदः प्रोत्कण्ठ उद्गायति रौति नृत्यति यदाग्रहग्रस्त इव क्वचिद्धसत्याक्रन्दते ध्यायति वन्दते जनम् मुहुष्वसन्वक्ति हरे जगत्पते नारायणेत्यात्मगतिर्गतत्रपः तदा पुमान्मुक्तसमस्तबन्धनस्तद्भावभावानुकृताशया कृतिः निर्दग्धबीजानुषयो महीयसा भक्तिप्रयोगेण समेत्यधोक्षजम् अधोक्षजालापमिहाशुभात्मनः शरीरिणः संसृतिचक्रशातनम् तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास्ततो भजध्वं हृदये हृदीश्वरम् कोटिप्रयासोऽसुरबालका हरेरुपासने स्वे हृदि छिद्रवत्सतः अस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः रायः कलत्रं पशवः सुतादयो गृहामही कुञ्जरकोशभूतयः सर्वार्थकामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत्प्रियञ्चलाः एवं हि लोकाः क्रतुभिः कृता अमीक्षयिष्णवः सातिशयाननिर्मलाः तस्माददृष्टश्रुतदूषणं परं भक्त्यैकयेशं भजतात्मलब्धये यदर्थमिह कर्माणि विध्यङ्गान्यसकृन्नरः करोत्यतो विपर्यासममोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मणः सदाप्नोतीह या दुःखमनीहायां सुखोन्नतिम् कामान् कामयते काम्यान् यदर्थ इह पूरुषः स वै देहस्तु पारक्यो भङ्गुरो यात्युपैति च किमु व्यवहितापत्यदारागारधनादयः राज्यकोशगजामात्यभृत्याप्ता ममतास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैर्पूर्णानन्दमहो दधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देही देहेनात्मानुवर्तिना कर्मभिस्तनुते देहमुभयं त्वविवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानीह यात्मानमनीहं हरिमीश्वरम् सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः स्वकृतैः कृतानां बीजसंज्ञितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्याद् यथा वयम् नालन्द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः
प्रीणनाय मुकुन्दस्य न वृत्तन्न बहुज्ञता न दानन्न तपो नेज्या न शौचन्न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद्विडम्बनम् ततो हरौ भगवति भक्तिं कुरुत दानवाः आत्मौपं येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्राव्रजौकसः खगामृगाः पापजीवाः सन्ति ह्यच्युतताङ्गताः एतावानेव लोकेऽस्मिन् पुंसां स्वार्थः परस्मृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्रात्मदर्शनम् नारद उवाच अथ दैत्यसुताः सर्वे श्रुत्वा तदनुवर्णितम् जगृहुर्निरवद्यत्वान्नैव गुरुवनुशिक्षितम् अथाचार्यसुतस्तेषां बुद्धिमेकान्तसंस्थिताम् आलक्ष्य भीतस्त्वरितो राज्ञ आवेदयद्यथा श्रुत्वा तदप्रियं दैत्यो दुस्सहन्तनयानयम् कोपावेशचलद्गात्रः पुत्रं हन्तुं मनो दधे क्षिप्त्वा परुषया वाचा प्रह्लादमतदर्हणम् आहेक्षमाणः पापेन तिरश्चीनेन चक्षुषा प्रश्रयावनतन्दान्तं बद्धाञ्जलिमवस्थितम् सर्पः पदाहत इव श्वसन् प्रकृतिदारुणः हिरण्यकशिपुरुवाच हे दुर्विनीतमन्दात्मन् कुलभेदकराधमा स्तब्धं मच्छासनोद्धूतं नेष्ये त्वाद्ययमक्षयम् क्रुद्धस्य यस्य कम्पन्ते त्रयो लोकाः सहेश्वराः तस्य मे भिहितं मूढशासनं किं बलोत्यगाः प्रह्लाद उवाच न केवलं मे भवतश्च राजन् स वै बलं बलिनां चापरेषाम् परावरेषां स्थिरजङ्गमा ये ब्रह्मादयो येन वशं प्रणीताः स ईश्वरः काल उरुक्रमोऽसावोजः सहस्रत्वबलेन्द्रियात्मा स एव विश्वं परमस्वशक्तिभिः सृजत्यवत्यत्तिगुणत्रयेशः जह्यासुरं भावमिमं स्वमात्मनः समं मनोधत्स्व न सन्ति विद्विषः ऋते जितादात्मन उत्पथस्थितात् तद्विध्यनन्तस्य महत्समर्हणम् दस्यून्पुरं षण्ण विजित्य लुम्पतो मन्यन्त एके स्वजिता दिशो दश जितात्मनोऽज्ञस्य समस्य देहिनां साधोः स्वमोहप्रभवाः कुतः परे हिरण्यकशिपुरुवाच व्यक्तं त्वं मर्तुकामोऽसि योतिमात्रं विकत्थसे मुमूर्षूणां हि मन्दात्मन्ननु स्युर्विप्लवा गिरः यस्त्वया मन्दभाग्योक्तो मदन्यो जगदीश्वरः क्वासौ यदि स सर्वत्र कस्मात् स्तम्भेन दृश्यते सोऽहं विकत्थमानस्य शिरः कायाद्धरामि ते गोपायेत हरिस्त्वाद्य यस्ते शरणमीप्सितः नारद उवाच एवं दुरुक्तैर्मुहुरर्दयन् रुषा सुतं महाभागवतं महासुरः खड्गं प्रगृह्योत्पतितो वरासनात् स्तम्भं तताडातिबलस्वमुष्टिना तदैव तस्मिन्निनदोति भीषणो बभूव येनाण्डकटाहमस्फुटत् यं वै स्वधिष्ण्योपगतं ह्यजादयः श्रुत्वा स्वधामाप्ययमङ्गमे निरे अभिक्रमन् पुत्रवधेप्सुरोजसा निशम्य निर्ह्रादमपूर्वमद्भुतम् अन्तःसभायान्न ददर्श तत्पदं वितत्र सूर्येण सुरारियूथपाः सत्यं विधातुं निजभृत्यभाषितं व्याप्तिं च भूतेष्वखिलेषु चात्मनः अदृश्यतात्यद्भुतरूपमुद्वहन् स्तम्भे सभायान्न मृगन्न मानुषम् ससत्वमेवं परितो विपश्यन् स्तम्भस्य मध्यादनुनिर्जिहानम् नायं मृगो नापि नरो विचित्रमहो किमेतन्नृमृगेन्द्ररूपम् मीमांसमानस्य समुत्थितोऽग्रतो नृसिंहरूपस्तदलं भयानकम् प्रतप्तचामीकरचण्डलोचनं स्फुरत्सटाकेसरजृम्भिताननम्
करालदंष्ट्रं करवालचञ्चलं क्षुरान्तजिह्वं भ्रुकुटीमुखोल्बणम् स्तब्धोर्ध्वकर्णं गिरिकन्दराद्भुतव्यात्तास्य नासं हनुभेदभीषणम् दिवि स्पृशत्कायमदीर्घपीवरग्रीवोरुवक्षस्थलमल्पमध्यमम् चन्द्रांशुगौरैश्छुरितं तनूरुहैर्विश्वग्भुजानीकशतैर्नखायुधम् दुरासदं सर्वनिजेतरायुधप्रवेकविद्रावितदैत्यदानवम् प्रायेण मेयं हरिणौ रसारिणा वधस्मृतोऽनेन समुद्यतस्य किम् एवं ब्रुवंस्त्वभ्यपतद्गदायुधो नदन् नृसिंहं प्रति दैत्यकुञ्जरः अलक्षितोऽग्नौ पतितः पतङ्गमो यथा नृसिंहौजसि सोऽसुरस्तथा न तद्विचित्रं खलु सत्त्वधामनि स्वतेजसांशेन पुरापि बत्तमः ततोऽभिपद्याभ्यहनन्महासुरोरुषा नृसिंहं गदयोरुवेगया तं विक्रमन्तं सगदं गदाधरो महोरगन्तार्क्ष्यसुतो यथाग्रहीत् स तस्य हस्तोत्कलितस्तदासुरो विक्रीडतो यद्वदहिर्गरुत्मतः असाध्वमन्यन्तहृतौजसो मराघनच्छदा भारतसर्वधिष्ण्यपाः तं मन्यमानो निजवीर्यशङ्कितं यद्धस्तमुक्तो नृहरिं महासुरः पुनस्तमासज्जत खड्गचर्मणि प्रगृह्य वेगेन गतश्रमो मृधे तं श्येन वेगं शतचन्द्रचर्मभिश्चरन्तमच्छिद्रमुपर्यधो हरिः कृत्वाट्टहासं खरकेसरोल्बणो निमीलिताक्षं जगृहे महाजवः विश्वक्स्फुरन्तं ग्रहणातुरं हरिर्व्यालो यथा खुङ्कुलिशाक्षतत्वचम् द्वार्यूरवापात्य ददारलीलया नखैर्यथा हिङ्गरुडो महाविषम् संरम्भदुष्प्रेक्ष्यकराललोचनो व्यात्ताननान्तं विलिहन् स्वजिह्वया असृग्वसाक्तारुणकेसराननो यथान्त्रमाली द्विपहत्यया हरिः नखाङ्कुरोत्पाटितः हृत्सरोरुहं विसृज्य तस्यानुचरानुदायुधान् अहं समन्तान्नखशस्त्रपाणिभिर्दोर्दण्डयूथानुपथान् सहस्रशः सटावधूता जलदाः परापतङ्ग्रहाश्च तद्दृष्टिविनष्टरोचिषः अम्भोधयश्वासहता विचुक्षुभुर्निर्ह्रादभीता दिगिभा जहुर्दिशः द्यौस्तत्सटाक्षिप्तविमानसङ्कुला प्रोत्सर्पतक्ष्मा च पदातिपीडिता शैलाः समुत्पेतुरमुष्य रंहसा तत्तेजसा खङ्ककुभो नरेजिरे ततः सभायामुपविष्टमुत्तमे नृपासने संभृततेजसं विभुम् अलक्षितद्वैरथमत्यमर्षणं प्रचण्डवक्त्रन्न बभाज कश्चन निशाम्यलोकत्रयमस्तकज्वरन्तमादिदैत्यं हरिणा हतं मृधे प्रहर्षवेगोत्कलितानना मुहुः प्रसूनवर्षैर्ववृषः सुरस्त्रियः तदा विमानावलिभिर्नभस्थलं दिदृक्षतां सङ्कुलमासनाकिनाम् सुरानकादुन्दुभयो विनेदिरे गन्धर्वमुख्याननृतुर्जगुश्रियः त उपव्रज्य विबुधा ब्रह्मेन्द्रगिरिशादयः ऋषयः पितरः सिद्धा विद्याधरमहोरगाः मनवः प्रजानां पतयो गन्धर्वाप्सरचारणाः यक्षाः किं पुरुषास्तातवेतालाः सह किन्नराः ते विष्णुपार्षदाः सर्वे सुनन्दकुमुदादयः मूर्ध्नि बद्धाञ्जलिपुटा आसीनन्तीव्रतेजसम् ईडिरे नरशार्दूलन्नातिदूरचराः पृथक् ब्रह्मोवाच नतोऽस्म्यनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिसंयमान् गुणैः स्वलीलया सन्दधते व्ययात्मने रुद्र उवाच कोपकालो युगान्तस्ते हतो यमसुरोल्पकः तत्सुतं पाह्यनुसृतं भक्तं ते भक्तवत्सल इन्द्र उवाच प्रत्यानीताः परमभवतात्रायतानः स्वभागा दैत्याक्रान्तं हृदयकमलं त्वद्गृहं प्रत्यबोधि
कालग्रस्तं कियदिदमहो नाथ शुश्रूषतान्ते मुक्तिस्तेषान्न हि बहुमता नारसिंहापरैः किम् ऋषय ऊचुः त्वन्नस्तपः परममात्थ यदात्मतेजो येनेदमादिपुरुषात्मगतं समस्तम् तद्विप्रलुप्तममुनाद्य शरण्यपालरक्षागृहीत वपुषा पुनरन्वंस्थाः पितर ऊचुः श्राद्धानि नोऽधिबुभुजे प्रसभन्तनूजैर्दत्तानि तीर्थसमये तिलाम्बुचा पिबत् तस्योदरान्नखविदीर्णवपाद्य आर्च्छत्तस्मै नमो भगवतेऽखिलकर्मगोप्त्रे सिद्धाऊचुः यो नो गतिं योगसिद्धामसाधुरहार्षीद्योगतपोबलेन नानादर्पन्तन्नखैर्विर्ददार तस्मै तुभ्यं प्रणतास्मो नृसिंह विद्याधराऊचुः विद्यां पृथग्धारणयानुरुद्धान्यषेधदज्ञो बलवीर्यदृप्तः स येन सङ्ख्ये पशुवद्धतस्तं महानृसिंहं प्रणतास्म नित्यम् नागाऊचुः येन पापेन रत्नानि स्त्रीरत्नानि हृतानि नः तद्वक्षः पाटनेनासान् दत्तानन्दनमोऽस्तु ते मनव ऊचुः मनवो वयं तव निदेशकारिणो दितिजेन देव परिभूतसेतवः भवता खलः स उपसंहृतः प्रभो करवामते किमनुषाधिकिङ्करान् प्रजापतय ऊचुः प्रजेशा वयन्ते परेशाभिसृष्टा न येन प्रजा वै सृजामो निषिद्धाः स एष त्वया भिन्नवक्षास्तु शेते जगन्मङ्गलं सत्त्वमूर्तेऽवतारः गन्धर्वाऊचुः वयं विभोते नटनाट्यगायका येनात्मसाद्वीर्यबलौजसा कृताः स एष नीतो भवता दशामिमां किमुत्पथस्थः कुशलाय कल्पते चारणाऊचुः हरे तवाङ्घ्रिपङ्कजं भवापवर्गमाश्रिताः य एष साधुहृच्छ्रयस्त्वया सुरः समापितः यक्षाऊचुः वयमनुचरमुख्याः कर्मभिस्ते मनोज्ञैस्त इह दितिसुतेन प्रापिता वाहकत्वम् अनुजनपरितापं तत्कृतं जानता ते नरहर उपनीतः पञ्चतां पञ्चविंश किं पुरुषा ऊचुः वयं किं पुरुषास्त्वन्तु महापुरुष ईश्वरः अयं का पुरुषो नष्टोऽधिकृतः साधुभिर्यतः वेताला ऊचुः सभासु सत्रेषु तवामलं यशो गीत्वा सपर्यां महतीं लभामहे यस्तान् व्यनैषीद्भृशमेष दुर्जनो दिष्ट्या हतस्ते भगवन् यथामयः किन्नरा ऊचुः वयमीश किन्नरगणास्तवानुगा दितिजेन विष्टिममुनानुकारिताः भवता हरे सवृजिनोपसादितो नरसिंहनाथ विभवाय नो भव विष्णुपार्षदा ऊचुः अद्यैतद्धरिनररूपमद्भुतं ते दृष्टन्नः शरणद सर्वलोकशर्मा सोऽयन्ते विधिकर ईश विप्रशापात्तस्येदम् निधनमनुग्रहाय विद्मः।